इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। ओम गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। एतावत्पर्यन्तं महर्षिणा कणादेन प्रणीते वैशेषिकसूत्रे पंचविंशति सूत्राणि अस्माभिः दृष्टानि। इतः परं षोडश सूत्रमस्ति, तत्र गुणलक्षणमिति। सूत्रं पठ्यते। द्रव्याश्रयी अगुणवान् संयोग विभागेषु अकारणम् अनपेक्षः इति गुणलक्षणम्। द्रव्याश्रयी अगुणवान् संयोग विभागेषु अकारणम् अनपेक्षः इति गुणलक्षणम्। अत्र द्रव्याश्रयी इति एकं पदं, गुणवान् इति द्वितीयं पदं, संयोग विभागेषु इति तृतीयं पदं, अकारणम् इति चतुर्थं पदं, अनपेक्षः इति पंचमं पदं, इति षष्ठं पदं, गुणलक्षणम् इति सप्तमं पदम्। आहत्य सप्तपद घटितम् इदं सूत्रम्। अत्र इतः पूर्वं द्रव्यं निरूपितम् इति कृत्वा द्रव्यानन्तर्वर्ती गुणस्वरूपम् इदानीं निरूप्यते। द्रव्याश्रयी अगुणवान् संयोग विभागेषु अकारणम् अनपेक्ष इति गुणलक्षणम् इति सूत्रम्। द्रव्याश्रयी इत्यनेन द्रव्यम् आश्रयितुं शीलम् अस्य इति द्रव्याश्रयी। नाम गुणः द्रव्यम् आश्रित्यैव तिष्ठति इति कृत्वा द्रव्यसमवेतः भवति गुणः इत्यस्मिन् अर्थे द्रव्याश्रयी इति अत्र पदं निक्षिप्तं। तर्हि द्रव्यसमवेतत्वं भवद्भिः अवलोकयितुं शक्यते। गुणखण्डे मुक्तावल्यामपि अथ द्रव्याश्रिता ज्ञेयाः निर्गुणा निष्क्रियाः गुणाः इति कारिका वर्तते। तत्रापि द्रव्याश्रिताः, द्रव्ये आश्रितः गुणः, द्रव्ये समवायसम्बन्धेन वर्तमानः गुणः इत्यस्मिन् अर्थे द्रव्याश्रितः इति पदं तत्र कारिकायां निक्षिप्तम्। तथैव तदभिप्रायेनैव अत्रापि द्रव्याश्रयी इत्युक्तौ द्रव्यसमवेतत्वम् इति अर्थः अत्र प्रतीयते। इति द्रव्याश्रयी इति पदस्य अर्थः अत्र वर्णितः। ततः परम् अगुणवान् इति अस्ति। इदानीं द्रव्याश्रितत्वं गुणस्य लक्षणम् इति उच्यते चेत् द्रव्याश्रितत्वं द्रव्येऽपि अस्ति। कपालाश्रितत्वं घटे द्रव्ये वर्तते, तन्त्वाश्रितत्वं पटे वर्तते, तन्तौ समवायसम्बन्धेनैव वर्तते पटः इति द्रव्याश्रितत्वं द्रव्ये वर्तते इति अतिव्याप्तिः स्यात्। अतः इमाम् अतिव्याप्तिं परिहर्तुम् अत्र अगुणवान् इति द्वितीयं पदं निक्षिप्तम्। तर्हि घटो वा पटो वा
गुणवान् वर्तते अगुणवान् न भवति इति कृत्वा द्रव्ये अतिव्याप्तिवारणार्थम् अगुणवान् इति सूत्रे एतत् पदं समागतम्। तर्हि द्रव्याश्रितत्वम् अगुणवत्वम् इति उच्यते चेत् द्रव्येनातिव्याप्तिः गुणे तु समन्वयः भवति, परन्तु कर्मणि अतिव्याप्तिर्भवति खलु इति काचित् आशंका। कथमिति चेत् कर्मणः द्रव्यनिरूपित समवायसम्बन्धावच्छिन्न वृत्तित्वं द्रव्याश्रितत्वम् अस्ति, एवमेव कर्मणि गुणः नास्ति इति कृत्वा अगुणवत्वमपि अस्ति इति कृत्वा तत्र द्रव्याश्रयी अगुणवान् इत्युक्तौ कर्म भवति इति कृत्वा कर्मणि अतिव्याप्तिः। इमाम् अतिव्याप्तिं वारयितुं संयोगविभागेषु अकारणम् अनपेक्षः इति पदं दत्तम्। तत्र संयोगविभागेषु अनपेक्षं सत् कारणम् इत्युक्तौ कर्म भवति। तर्हि कर्मणि अतिव्याप्तिवारणार्थं संयोगविभागेषु अकारणम् अनपेक्षः इति यत् पदं दीयते तेन पदेन अत्र कर्मणि अतिव्याप्तिः वार्यते। कुतः इति चेत् कर्मणः संयोगविभागेषु अनपेक्षं सत् कारणं भवति कर्म। यः संयोगविभागेषु अनपेक्षस्तन् कारणं न भवति सः गुणः इति अर्थः अत्र प्रतिपादितः। किमर्थं संयोगविभागेषु अनपेक्षस्तन् कारणं कुतो न भवति इति चेत् संयोगविभागादीनां संयोगविभागौ प्रति सापेक्षत्वात् इति अत्र पदं दत्तं, व्याख्यानं कृतं। किं तात्पर्यम् इत्युक्तौ संयोगविभागेषु संयोगः कारणं भवति, किञ्चित् सापेक्षं सत् कारणं भवति। अनपेक्षं सत् कारणम् इत्युक्तौ कर्म एव भवति। संयोगविभागेषु कस्यापि सहकारिकारणता नास्ति, कस्य इत्युक्तौ कर्मणः एव। परन्तु संयोगादीनां संयोगं प्रति इत्युक्तौ कायपुस्तकसंयोगं प्रति हस्तपुस्तकसंयोगस्य कारणत्वे किञ्चित् सहकारिकारणं कर्म अपेक्षितं। कर्म विना तत्र हस्तपुस्तकसंयोगः कायपुस्तकसंयोगं प्रति हेतुर्न भवति इति कृत्वा किञ्चित् सापेक्षं सत् कारणं भवति संयोगविभागेषु गुणः। संयोगविभागेषु अनपेक्षं सत् कारणं भवति कर्म। अत एव उक्तं सूत्रे संयोगविभागेषु अकारणम् अनपेक्ष इति गुणलक्षणम् इति अत्र व्याख्या कृता। तथा च द्रव्याश्रयी अगुणवान् संयोगविभागेषु अकारणम् अनपेक्षः इति गुणलक्षणम् इति 16तमम् इदं सूत्रम् अत्र वर्णितम्। इतः परं 17तमं सूत्रम् कर्मणः लक्षणम् उद्देशक्रमानुसारेण तृतीयः पदार्थः अस्ति कर्म, तस्य लक्षणम् उच्यते। एकद्रव्यम् अगुणं संयोगविभागेषु अनपेक्षकारणम् इति कर्मलक्षणम्। एकद्रव्यम् अगुणं संयोगविभागेषु अनपेक्षकारणम् इति कर्मलक्षणम्। अत्र एकद्रव्यम् इति एकं पदम्, अगुणम् इति द्वितीयं पदम्, संयोगविभागेषु इति तृतीयं पदम्, अनपेक्षकारणम् इति चतुर्थं पदम्, इति पंचमं पदम्, कर्मलक्षणम् इति षष्ठं पदम्। तर्हि आहत्य अस्मिन् सूत्रे 6 पदानि सन्ति। एकद्रव्यम् इत्यस्य कः अर्थः? एकमेव द्रव्यम्
आश्रयः यस्य तत् एकद्रव्यम् एकमेव द्रव्यम् आश्रयः। इदानीं संयोगः इति यदि स्वीक्रियते संयोगः कयोः भवति द्रव्ययोः भवति तर्हि संयोग आश्रयः इत्युक्तौ अनेकद्रव्यं भवति द्रव्यद्वयं भवति द्रव्यत्रयं भवति अनेकद्रव्यं भवति संयोग आश्रयः। परन्तु कर्म तादृशं नास्ति कर्मणः आश्रयः एकमेव द्रव्यं भवति। तर्हि एकमेव द्रव्यम् आश्रयः यस्य तत् एकद्रव्यम् इति अत्र व्युत्पत्तिः दीयते। अनन्तरम् एकद्रव्यम् अगुणम् अगुणम् इत्यस्य न विद्यते गुणः यस्मिन् तत् अगुणम्। इदानीं कर्मणि गुणः न भवति गुणः कुत्र भवति द्रव्ये एव भवति। तर्हि कर्मणि गुणः न विद्यते तर्हि न विद्यते गुणः यस्मिन् तत् अगुणम् इति जातम्। अनन्तरं संयोग विभागेषु अनपेक्षं सत् कारणं कर्म कोऽर्थः इति चेत् स्वोत्पत्त्यनन्तर उत्पत्तिक भावभूत अनपेक्षं सत् इत्यर्थः। स्वोत्पत्त्यनन्तरं कर्मणः उत्पत्त्यनन्तरं संयोगस्य वा विभागस्य वा उत्पादने कस्यापि भावपदार्थस्य अपेक्षा नास्ति इत्यर्थः। तत्र प्रथमक्षणे संयोगः द्वितीयक्षणे विभागः तृतीयक्षणे पूर्वदेश संयोगनाशः चतुर्थक्षणे संयोगः। तत्र द्वितीयक्षणे उत्पद्यमानः यः विभागः तादृश विभागं प्रति कर्मणः कारणत्वम् अस्ति मध्ये कस्यापि भावपदार्थस्य सहकारं विना। तर्हि स्वोत्पत्त्यनन्तरं भावस्य अपेक्षा नास्ति। तर्हि भावपदार्थ अनपेक्षं सत् संयोगस्य उत्पत्तौ वा विभागस्य उत्पत्तौ वा कारणं भवति कर्म इति अर्थः आयाति। स्वोत्पत्त्यनन्तरं स्वोत्पत्त्यनन्तर उत्पत्तिक भावभूत अनपेक्षं सत् इत्यर्थः। किमर्थम् एवं व्याख्यानं क्रियते इति चेत् संयोगस्य उत्पत्तौ पूर्वदेश संयोग ध्वंसः अपि अपेक्षितः। कर्मणा प्रथमक्षणे कर्म द्वितीयक्षणे विभागः तृतीयक्षणे पूर्वदेश संयोग नाशः चतुर्थक्षणे संयोगः। तर्हि संयोगस्य उत्पत्तौ कर्मणा संयोगस्य उत्पत्तौ पूर्वदेश संयोग ध्वंसः अपेक्षितः। तर्हि ध्वंसं विना उत्तरदेश संयोगः नैव भवति इति कृत्वा तत्र संयोग विभागेषु पूर्वदेश संयोग ध्वंस रूप अभाव पदार्थ सहकारी कारणं कर्म भवति। तर्हि अनपेक्षं सत् कारणं कर्म इति कथं वा उच्यते इति प्रश्नः तत्र समाधीयते। अस्माकं भावपदार्थः नापेक्ष्यते इति अत्र प्रकृते वर्णितम्। पूर्वदेश संयोग ध्वंसः इत्युक्तौ अभावः तस्य तु अपेक्षा वर्तते तद् नास्ति इति नोच्यते। परन्तु स्वोत्पत्ति अनन्तरं कोऽपि भावः संयोगस्य वा विभागस्य वा जनने कर्मणः किमपि नापेक्ष्यते इत्यर्थे इदं वाक्यम् आगतं। संयोग विभागेषु अनपेक्ष कारणम् इति कर्म। तर्हि किमागतम् इत्युक्तौ एकद्रव्य
समवेतत्वं कर्मणः लक्षणं पुनः गुणशून्यत्वं कर्मणः लक्षणं पुनः संयोग विभाग निरूपित उत्पत्ति अनंतर उत्पत्तिक भावभूत अनपेक्षत्वे सति कारणत्वं कर्मणः लक्षणम् इति एतत् आहत्य सप्तपदानि सन्ति। एकद्रव्यम् अगुणं संयोग विभागेषु अनपेक्ष कारणम् इति कर्मलक्षणं षट्पदानि सन्ति। सप्तपदानि इति मया उक्तं, षट्पदानि सन्ति। तथा च एकद्रव्यम् अगुणं संयोग विभागेषु अनपेक्ष कारणम् इति कर्मलक्षणम् इति सप्तदशतमं सूत्रम् अत्र वर्णितम्। इतः परम् अष्टादशतमं सूत्रम्। द्रव्यगुणकर्मणां द्रव्यं कारणं सामान्यम् इति सूत्रम्। द्रव्यगुणकर्मणां द्रव्यं कारणं सामान्यम् इति। अस्य सूत्रस्य कति पदानि सन्ति इति चेत् द्रव्यगुणकर्मणाम् इति एकं पदं, द्रव्यम् इति द्वितीयं पदं, कारणम् इति तृतीयं पदं, सामान्यम् इति चतुर्थं पदं। तर्हि सर्वे अस्मिन् सूत्रे चत्वारि पदानि सन्ति इति अर्थः। सामान्यम् इत्यस्य अयमर्थः समानम् इति तात्पर्यम्। कुत्र समानम् चेत् द्रव्यगुणकर्मणां कारणं यदस्ति द्रव्यम् इति अन्वयः। त्रिषु अपि समानं कारणं द्रव्यम् इति आशयः अत्र। द्रव्ये एव द्रव्यम् उत्पद्यते, द्रव्ये एव गुणः उत्पद्यते, द्रव्ये एव कर्म उत्पद्यते। तर्हि द्रव्यगुणकर्मसु त्रिषु समानं कारणं किमस्ति इत्युक्तौ द्रव्यमेव इति अत्र सूत्रार्थः। एकस्मिन्नेव द्रव्ये समवायिकारणे द्रव्यगुणकर्माणि जायन्ते। तर्हि अनेन किं प्रतिपादितम् इत्युक्तौ द्रव्यं प्रति वा गुणं प्रति वा कर्म प्रति वा समवायिकारणता कुत्र अस्ति इत्युक्तौ द्रव्ये एव अस्ति। तर्हि द्रव्यस्य साधर्म्यं किम् इति चेत् सामान्यं नाम साधर्म्यं, समानः धर्मः। द्रव्यगुणकर्म कारणत्वं, द्रव्यगुणकर्म कारणत्वं, द्रव्यगुणकर्म निरूपित तादात्म्य संबंधावच्छिन्न कारणत्वं अथवा समवाय संबंधावच्छिन्न द्रव्यगुणकर्म अन्यतमनिष्ठ कार्यता निरूपित तादात्म्य संबंधावच्छिन्न कारणताश्रयत्वं द्रव्यस्य समानः धर्मः इति अत्र अष्टादशतमे सूत्रे वर्णितम्। इतः परम् एकोनविंशतितमं सूत्रम्। तथा गुणः एवं योजना कर्तव्या। तथा गुणः इत्यस्य गुण असमवायि कारणकत्वं त्रयाणां द्रव्यं प्रति वा गुणं प्रति वा कर्म प्रति वा गुणः कारणं सामान्यम् इति अर्थः वर्णयितुं शक्यते। द्रव्यं प्रति गुणः कथं कारणं भवति इति चेत् द्रव्यं पटः, पटं प्रति गुणः कः गुणः तन्तुसंयोगः, तन्तुसंयोगात्मकः यः गुणः द्रव्यं प्रति पटं प्रति कारणम् अस्ति इति गुणस्य द्रव्यकारणत्वम् आगतम्। द्वितीयं गुणं प्रत्यपि गुणः कारणम्।
कीदृशं गुणं प्रति पटरूपं प्रति तन्तुरूपं गुणः कारणम्। एवमेव कर्म प्रत्यपि गुणः कारणम्। आद्यपतनं प्रति आद्यपतनम् इति किञ्चित् कर्म, तादृश कर्म प्रति गुणः गुरुत्वं कारणम् अस्ति। तर्हि आगत्य किं जातं, गुणः द्रव्यं प्रत्यपि कारणं, गुणं प्रत्यपि कारणं, कर्म प्रत्यपि कारणम् इति कृत्वा द्रव्यगुणकर्मणां गुणः कारणं सामान्यम् इत्यस्मिन् अर्थे तथा गुणः इति सूत्रम् अत्र 19विंशतितमं सूत्रं वर्णितम्। इदानीं विचारः कर्तव्यः, द्रव्यं प्रति नाम पटं प्रति तन्तुसंयोगः गुणः कारणमिति भवता उक्तम्। कीदृशं कारणम् इति चेत् असमवायिकारणम्। तत्र असमवायिकारणं द्विविधमस्ति। तत्रापि कीदृशम् असमवायिकारणम् इति चेत् प्रथम असमवायिकारणमेव। किन्नाम प्रथम असमवायिकारणत्वम्? समवायसम्बन्धावच्छिन्न कार्यतानिरूपित समवायसम्बन्धावच्छिन्न कारणताश्रयत्वं प्रथम असमवायिकारणस्य स्वरूपम्। तर्हि समवायसम्बन्धावच्छिन्न पटत्वावच्छिन्न कार्यतानिरूपित समवायसम्बन्धावच्छिन्न तन्तुसंयोगनिष्ठाया कारणता सा एव प्रथम असमवायिकारणता इति शब्देन उच्यते। अत्र तन्तुसंयोगः समवायसम्बन्धेन तन्तौ अस्ति, तत्रैव तन्तौ समवायसम्बन्धेन पटात्मकं द्रव्यं जायते इति कृत्वा द्रव्यं प्रति कारणं गुणः संयोगः तन्तुसंयोगः जातः इति अभिप्रायः। अस्तु, इदानीं द्वितीयं गुणं प्रति गुणः कारणम् इत्युक्तं। तत्रापि कीदृशं कारणम् इति चेत् द्वितीय असमवायिकारणम् इति उच्यते। तत्र पटरूपं प्रति तन्तुरूपाख्यः गुणः कारणम्। कथं? तन्तुरूपं स्वसमवायि समवेतत्व संबंधेन पटे अस्ति। स्वं तन्तुरूपं स्वसमवायि तन्तुः तत्समवेतत्वं पटे अस्ति। तत्रैव पटे समवाय संबंधेन पटरूपं वर्तते इति कृत्वा समवाय संबंधावच्छिन्न पटरूपत्वावच्छिन्न कार्यता निरूपित स्वसमवायि समवेतत्व संबंधावच्छिन्ना या तन्तुरूपनिष्ठा कारणता सा द्वितीय असमवायि कारणता। एतदेव गुणं प्रति गुणः कारणम् इत्यभिप्रायेण अत्र वर्ण्यते। इतः परं तृतीयं कर्म प्रति गुणः कारणम् इति उक्तम्। तत्रापि कीदृशं कारणम् इति चेत् प्रथम असमवायि कारणमेव। तत्र कर्म आद्यपतनम् इति प्रथमम् आद्यपतनम् इति कर्म, तत्प्रति गुरुत्वम् असमवायि कारणम् अस्ति। समवाय संबंधावच्छिन्न आद्यपतननिष्ठ कार्यता निरूपित समवाय संबंधावच्छिन्न गुरुत्वनिष्ठाया कारणता सा असमवायि कारणता। तथा च गुणः यः अस्ति सः गुणः द्रव्यं प्रत्यपि कारणं, गुणं प्रत्यपि कारणं, कर्म प्रत्यपि कारणम् इति कृत्वा द्रव्यगुणकर्मणां गुणः कारणं सामान्यम् इत्यभिप्रायेण तथा गुणः इति पदद्वयघटितम् इदं सूत्रम् अत्र 19विंशतितमं सूत्रं वर्णितम्। अस्तु, इदानीं कर्मणः किं लक्षणं, कर्मणः किं साधर्म्यम् इति विषये अत्र निरूप्यते 20तमं सूत्रम्। संयोग विभाग वेगानां कर्म कारणं समानम् इति एवं योजना कर्तव्या। अत्र कारणमिति पदं नास्ति, कारणमिति पदम् अनुवर्तते। सूत्रं तु एतदेव अस्ति, संयोग विभाग वेगानां कर्म समानम्। पदत्रयमस्ति अत्र। संयोग विभाग वेगानाम् इति एकं पदं, कर्म इति द्वितीयं पदं, समानमिति तृतीयं पदं। तर्हि संयोग विभाग वेगानां किं कारणम् इति चेत् कर्म कारणम् इति उच्यते।
एकैकं पश्यामः। संयोगं प्रति नाम इदानीम् अस्माभिः उक्तं खलु प्रथमतः क्रिया, क्रियातः विभागः, विभागात् पूर्वदेशसंयोगनाशः, ततः परम् उत्तरदेशसंयोगः भवति। तर्हि तथाविधसंयोगं प्रति किं कारणमस्ति इत्युक्तौ कर्म कारणमस्ति इति समवायसम्बन्धावच्छिन्न समवायहस्ते क्रिया जाता, क्रियावशादेव तरुहस्तसंयोगः जातः। तर्हि तरुहस्तसंयोगः समवायसम्बन्धेन कुत्र अस्ति इत्युक्तौ हस्ते अस्ति। तत्रैव हस्ते कर्म जातमिति कृत्वा एतत् कारणम् असमवायिकारणम् इति उच्यते। तर्हि कथं वा वक्तव्यमत्र इति चेत् समवायसम्बन्धावच्छिन्न संयोगत्वावच्छिन्न संयोगनिष्ठकार्यता निरूपित समवायसम्बन्धावच्छिन्न कर्मनिष्ठकारणता एतदेव इयमेव कारणता अत्र अभिप्रेता इति तात्पर्यम्। विभागविषयेपि इत्थमेव। मम हस्ततरु संयोगः अस्ति इदानीं मम हस्ते क्रिया जाता, क्रियावशात् हस्ततरु विभागः जातः। तर्हि एतादृशविभागं प्रति हस्तविभागं प्रति किं कारणम् इत्युक्तौ हस्तकर्म हस्तक्रिया एव कारणम्। तर्हि समवायसम्बन्धावच्छिन्न विभागत्वावच्छिन्न कार्यता निरूपित समवायसम्बन्धावच्छिन्न कर्मनिष्ठा कारणता एव अत्र विवक्षिता। एतत् जातम्। अनन्तरम् आद्यपतनं जातं फले, आद्यपतनात् परं फले वेगः जायते। तथाविध वेगं प्रति किं कारणम् इत्युक्तौ पतनं कारणम्। तर्हि पतनाख्यं यत् कर्म वेगं प्रत्यपि कारणमस्ति इति कृत्वा संयोगविभागवेगानां कर्म समानम् इति। संयोगविभागवेग असमवायिकारणता कर्मणः लक्षणम् इति अत्र विंशतितमे सूत्रे अत्र प्रतिपादितम्। तथा च संयोगविभागवेगानां कर्म समानम् इति। इतः परम् 21तमं सूत्रम्। न द्रव्याणां कर्म, द्रव्यं प्रति कर्म कारणं न भवति, द्रव्यं प्रति कर्म कारणं न भवति इति अत्र प्रतिपाद्यते। न द्रव्याणां कर्म कारणं, कारणमिति शब्दः अत्रापि अनुवर्तते। कस्य कस्य किं कारणं न भवति इति अत्र प्रतिपाद्यते। द्रव्यं प्रति गुणः कारणं, द्रव्यं प्रति द्रव्यं कारणं, परन्तु कर्म द्रव्यं प्रति तु कारणं न भवति इति अत्र तात्पर्यम्। इदानीं कश्चन प्रश्नः। क्रियावता द्रव्येण आरम्भकसंयोगः जायते। कपालद्वयसंयोगः कथं वा जायते? कपाले कर्म अस्ति चेत् कपाले संयोगः भवति। तर्हि क्रियावत् कपालं संयोगं जनयति, ततः परं घटः आगच्छति। तर्हि घटं प्रति कर्म कारणमेव खलु भवति, द्रव्यं प्रति कर्म कारणमेव खलु भवति। तर्हि कथं वा भवद्भिः कर्म न कारणम् इति उच्यते इति प्रश्नः अथवा सन्देहः एवम् उद्भावितः। तदा उच्यते कर्म तावत् द्रव्याणां न कारणं, कर्म तावत् द्रव्याणां न कारणम् इति अत्र सूत्रार्थः प्रतिपादितः। तर्हि अस्मिन् सूत्रे न द्रव्याणां कर्म इत्यत्र पदत्रयमस्ति। न द्रव्याणां कर्म इति पदत्रयमस्ति। तर्हि न द्रव्याणां कर्म नाम द्रव्यनिरूपित कारणत्वाभावः कर्मणः स्वरूपम्। अत्र कर्मणि द्रव्यनिरूपित कारणत्वाभावः अस्ति इति तात्पर्यम्। कुतः? व्यतिरेकात् इति 22तमं सूत्रम्। किमर्थं भवद्भिः द्रव्यकारणत्वं कर्मणः न स्वीक्रियते इति चेत्
कर्मसत्त्वे द्रव्यसत्त्वं कर्माभावे द्रव्याभावः इति अन्वयव्यतिरेकौ अपेक्ष्येते। परन्तु अत्र व्यतिरेकात् नाम कर्म नास्ति चेदपि द्रव्यम् उत्पद्यते। कथं? कर्म विभागः पूर्वदेश संयोगनाशः ततः परम उत्तरदेश संयोगः कपालद्वय संयोगः जातः। ततः परम कर्म नष्टं, कर्मणः ध्वंसो जातः। परन्तु सः संयोगस्तु वर्तते। येन संयोगेन घटः जायते इति कृत्वा कर्माभावेपि तत्र द्रव्यम् उत्पद्यते इति कृत्वा द्रव्यं प्रति कर्म न कारणम् इति अत्र सूत्रार्थः प्रतिपादितः व्यतिरेकात् इति। कर्माभावेपि तत्र द्रव्यस्य उत्पत्तिः दृश्यते इति कृत्वा द्रव्यं प्रति कर्म न कारणम् इति 22तमं सूत्रं प्रतिपादितम्। इतः परं 23तमं सूत्रं द्रव्याणां द्रव्यं कार्यं सामान्यं नाम द्रव्यं प्रति द्रव्यं कार्यमपि भवति। इत्युक्तौ द्रव्यनिष्ठ कारणता निरूपित कार्यता द्रव्ये भवति। द्रव्यस्य कार्यत्वमपि साधर्म्यम् इति इदानीं प्रतिपाद्यते अत्र 23तमे सूत्रे। इतः पूर्वं द्रव्यस्य द्रव्यनिरूपित कारणत्वम् अस्ति इति प्रतिपादितम्। द्रव्याणां तत्र द्रव्यगुणकर्मणां द्रव्यं कारणं सामान्यम् इत्यत्र द्रव्यस्य द्रव्यनिष्ठ कार्यता निरूपित कारणता अस्ति इति 18तमे सूत्रे प्रतिपादितम्। इदानीं किम् उच्यते इत्युक्तौ द्रव्याणां द्रव्यं कार्यं सामान्यम् इति सूत्रबलेन किम् उच्यते इत्युक्तौ द्रव्यनिष्ठ कारणता निरूपित कार्यत्वं द्रव्ये अस्ति इति अत्र प्रतिपाद्यते। एतत् व्याख्यानम् अग्रिमसन्दर्भे वयं कुर्मः, अत्र स्थापयामः। ओम गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नमस्काराः।